श्रीमद्भगवद्गीते चतुर्थोऽध्यायः ज्ञानकर्मसन्न्यासयोगः। श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान् मनवे प्राग मनोरिक्ष्वागवे ब्रवीत् एवं परम्परा प्राप्तमिमं राजर्षयो विदुः सकालेनेकमकता योगो नष्टपरन्तप स एवायं मया धृत्य योगप्रोक्तपुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम् अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतत् विजानीयां त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन धान्यकं वेद सर्वाणि न त्वं वेद परन्तप अजोऽपि सन्नव्ययात्मा भूतानां ईश्वरोऽभिशन् प्रकृतिं स्वामधिष्ठाय सम्भवानात्ममायया यदा यथा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतराग भयक्रोधा मन्मया माबुभाषिताः बहवो ज्ञानतपसा भूता मद्भावमागताः ये यदा मां प्रपद्यन्ते तां तथैव भजाम्यहं मम वर्त्मानुवर्धन्ते मनुष्या पार्थ सर्वजग काङ्क्षन्त कर्मणां सिद्धिं यजन्त इह देवताः शिब्रं हि मानुषे लोके सिद्धिर्भवतु कर्मजा चादुवर्ण्यं मया सृष्टं गुणकर्मविभागजग तस्य कर्तारम् अभिमां विद्यः कर्तारमव्ययम् न मां कर्माणि लिम्बन्ति न मे कर्मबले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः गुरुकर्मैव तस्मात् त्वं पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षयसे ये शुभात् कर्मणो ह्यभिबोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यकर्म य पश्येत कर्मणि च कर्मयग स बुद्धिमान् मनुष्येषु स युक्त कृष्णकर्मकृत् यस्य सर्वे समारम्भा कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहु पण्डितं बुधाः त्यक्त्वा कर्मबलाशङ्गं निद्रतृतो निराशयः कर्मणि अभिवृद्धोऽपि नैव किञ्चित् करोति शक निराचीर्यत चित्तात्मा त्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म कुर्वां नाप्नोति किल्बिषं यतृश्चलाभा सन्तुष्टा द्वन्द्वातीतो विमत्सरः